शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः पराशतम् विघ्नं निघ्नन्ति सततं विश्वक्सेनतमाश्रये। व्यासं वसिष्ठनप्तारं शक्तिपौत्रमकल्मषं पराशरात्मजं वन्दे शुक्तातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोकेकं लोकेकं परायणम्। स्तुवन्तकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमस्यंश्च यजमानस्थमेव च। अनादिनिधनं विष्णु सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मन् सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महद्भूतं सर्वभूतभवद्भवम्।
लोकनाथं मरीकाक्षं स्तुवैरर्चिन्नर सदा परमं यो महत्तेज परमं यो महत्तपः परमं यो महत्रंद परमं य परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां यो व्ययत्पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनि छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकीनन्दन त्रिसामाहृदयन्तस्य शान्त्यर्थे विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् पूर्वन्यासः श्रीवेदव्यास उवाच ॐ अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान्येषः अल्मष्टुप्छङ्गः श्रीमहाविष्णु परमोपासे मन्वारायणादेवता अन्नपांशोद्धवो भनलतिदीचं देवकीनन्दन षष्ठेतिशक्तिः उद्धव शोभरो देवति परमो मन्तः शन्खभन्नन्दकी च भीतकीलकम् शानन्दगन्धो विभगाधर केस्त्रम् रखोङ्गपाणिरक्षोखैतेत्रन् तिजनासानगः सामेति कवचम् आनन्दन् परब्रह्मेऽप्ययोनिः उत सदर्शन कानेति ते बन्धः किथधानं शिरोदं रि
शुक्लाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीततोषेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतारावादिभूताय भूवृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावन भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वर नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिर्व्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वर स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्तष्टा स्थविष्ठ स्थविरो धृरः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुपभाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधरो मधुसूदनः
विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभ संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धसिद्धि सर्वादिर्च्युतः वृषाकपिर्मे आत्मा सर्वयोगरिनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतस्थामरुवरारोः महातपाः सर्वदः सर्वदहामरविश्व सणोधणोर्गणः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कवि लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रचतुर्भुजः भाजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रसङ्ग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधरो मधुरः इन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशः पुः श्रीमान् मे आत्मा महात्रिधृक् महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषः स्रग्विवाचस्पतिरुदारधिः अग्रणिर्ग्रामणी श्रीमायारानेता सन्नीलः सहस्रं वृधावश्वात्न सहस्राक्षसहस्रपात् आवारतमो निवृत्तात्मा संवृतः समुद्रामतनः अहः संवर्तपावह्निरमियो धरणीधरः सप्रसागः प्रसन्नात्मा विश्वतः विश्वदुःखिदुः सत्कर्ता सत्प्रतः सार्धायजः वैनारायणं नरः प्रसंख्यो प्रमेया मा विशिष्टः शिष्टक छचः सद्धार्थः सिद्धसंकर्ता सिद्धृतः सिद्धिसार्धमनः वृषाहि वृषढो विष्णुर्विषपर्वा विशोदः वरधरो वर्धमान
भुजोदरधरो वाग्मे महान् जो वसतो वसः नैकरोतु दीर्घत्रोतः शिखरिष्टः कखाशमः ओजस्तिजोतितधा प्रकाशात्मा फता कर्मः विखस्पष्टचरो मन्कश्चन्दांशरभास्कर्कटिः अमृतांशुर्धहो धामा शशदण्डः सवेश्वरः पोषधं जगतः सेतः सत्यधर्मकराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत् कान्तः कामः कामप्रदः प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो विशः क्रोधः क्रोधकृत् कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमत्प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरः शौरिर्जनेश्वरः अनुकूलशतावरतः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः पथनको भनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह विरसायो व्यनस्थानसंस्थानस्थानदो द्रुहः परधि परमस्पष्टस्तुष्ट पुष्टशुभेक्षणः रामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वालुरधोक्षजः विटुसुदर्शनकाल परमेष्ठे परिग्रह उग्रसंदक्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणः प्रमाणं बीजमयम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिं नक्षत्रे क्षमः क्षामः समीहनः यज्ञेज्यो महेजश्च क्रतुः सत्रं सताङ्गत्यः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सुवशो व्यापी नैकात्मा नैककर्णखत्
वत्सरो वत्सुलो वत्सीरुत्नकरहोढनीश्वरः बर्मकुद्धर्मकद्धर्मे सखसच्चरं शरम् मरत्याटा सहस्रांशरविभाटाककलक्षण गभस्तन्दनः सप्कस्त संहो भोट महेश्वर मादिदेवो महादेवादरेशो देवखुरः तरुद्रोधक गुतात्मानदन्नः तयात्मा शरीरभूतगद्धोपतकेन्द्रो भूर्दुक्षिणः सुमुपोमृतुगः सोमः तरुगुत्तरुसप्तमः विनयो झरे सप्तसन्धोडाषाढः साधतां कथि जीवो वनयितो साक्षी मुकुन्दोऽमि पवित्रमः अंघो मितिरनन्दात्मा महोदयशोन्तक मजोनहर्हसाधायोजकामित्ते जमागनः आनन्दोऽनन्तनानन्द सत्यकर्मा पीलकमः महर्षिः कपिराजायः तुकग्नोमीतिनेककहि तदशाधर्षो महाशन्दः भवान्तक महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दीवनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिसामा सामगः सामनिर्वाणं भेषजं भिषक् संन्यासकृच्छ्मः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेः शयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निरुक्तात्मा संक्षेप्तक्षेमकृच्छ्यः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वडः श्रीदः श्रीशः श्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयः श्रीमालोकत्रयाश्रयः सक्षसङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्शोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः विनिरघातकिरीटः कुतं नो मिग्धावत्कनः गौरनिर्निहावीरः षोडशोर्ध्वमेश्वरः किनुकात्मा किनुकीशकीशगकीशिहारिणी कौमुदीवः कौमकलः कौमकौककतोधरः अनिर्देशगतिर्विष्णुविमालं कखमञ्जयः दम्हन्यकमहकृतम्हकम्हकम्ह विवर्णक्रमः ब्रह्मरक्काहणो ग्रन्हे कम्हद्नो ब्रह्मरक्कयः महाक्रमो महाकुर्मा महातेजो महोरुकः महाकतिर्महायच्छा महायज्ञा महाहावहे स्तुक्रंस्ततस्तोत्तरनतेः वर्णः परिता पुण्यः पुण्यते
चवस्केत गर्भवशरेत वसत्कटा वसद्गदो वासुदेवो वसुद समनाय हे विहे सत्कत सत्कत सक्क सत्थोक सत्पडायन शूरसेनो यदश्रेष्ठस्य निवासस्रालमः कगवासो वासुदे सर्वे समेयो मिला डर कहा डे दो कप्तो दे भिरो कातराजिता अशमार कर्म है मूर्तिर्त में तम तक तमः अनेक मूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकः सवः कः किं यत्तत्पदं नुत्तमम् लोकबन्धु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गती वीरः विषमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो विशोद्युतिधरः तिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दोरत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविज्जे सुवर्णबिन्दुरक्षोभ्य सर्वागीश्वरेश्वरः महारदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपु सर्वभ्यः सर्वतोमुखे सुलभः सुरवतः सिद्धः शत्रुजिच्युत्थुतापनः न्यग्रोधो दुम्बरो श्रद्धः शानुरान्ध्रनिशोदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कशस्थूलो गुणभृन्निर्गुणो महान् अधृतः सुडृतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः शमनः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमोऽयमः सत्तवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होऽर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग्विभः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमभूतः सनातनतमः कपिलः कपिरव्ययः स्वस्तितः स्वस्तिगत् स्वस्ति स्वस्तितः स्वस्तिगच्छिनः वरद्यः गुमनमेचित्थैविकम्योच्चकशोसनः शिताकिकः शक्तिसहर्षिशिरः शर्वरीकरः पुत्रः तेषिनो तीक्ष्णुतुक्षिणः शनिनो वरः अद्वित्तनो वीतभयः कन्निश्रवणतीर्तनः इत्तविनो तष्कतिरोकन्नेकशतमिनोषिणः वीरः रक्षणः सिन्धो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तशोचितमन्योर्धयोपः शिखरशोकधीरात्मा यदिशो ल्यादिशोतिशन् अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः
जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणविलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिग भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभिर्यज्ञकृद्यज्ञी यज्ञगुह्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः प्रखाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नम इति वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः मना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानव वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यति तरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेहः परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयं नैहोपजायते इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधि वासुदेवस्य वीरेण विधृतानि महात्मन् ससुरासुरगन्धर्वन् स यक्षोरर्गराक्षसं
जगद्दशे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्तं तेजो बलं धृतिः वासुदेवात्मकान्याः क्षेत्रं क्षेत्रज्ञैर्य च सर्वागमानामाचारः प्रथमं परिकल्प्यते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्घं चेतं चाकन्नारायणं भवम् योगं यानं पिता संचिन्तग्यशन्त्रुतिकर्मज व्यङ्गाः शास्तानि हिव्यान्मीतत्सर्वञ्जनातनम् एको वश्मरुमहद्धूतिं ठकद्भूतान्यनेभृशः तीन्योदव्याधिभूतिमागीर्ति विश्वभृदः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं प्रतीके चीतर्षशेयः आक्तं सभाले च विश्वेश्वरमजं देवं जगत यथमद्ययं भजन्ति ये पुष्करभ्रं मते यान्ति तरागवम् मते यान्ति तरागवम् अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतेन न संशयः स्तुतेन संशयः ॐ नमेति व्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नमेति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नमेति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमेति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवोऽनेके आर्तः विषयिणोऽस्य किल चिकिता धूरिशश योतिषवर्तमाना यस्सङ्केत्यनारायणसिद्धमर्थं विनक्कदुःखास्यकिनो कवन्ति पार्येण वोषा मनसयन्ति इव कथां लोवाकिकटे स्विधावात् करो मे द्विजत्सुखलं तस्मै नारायणार्यपि समर्पयामि इति श्रीविष्णोर्भवसहस्रनाम स्तोत्रं सन्तु